ध्यानम् ध्यायेत् षण्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितम् बालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितम् कर्णालम्बितकुण्डलप्रविलसद्गण्डस्थलाशोभितम् किञ्चित् कङ्कणकिङ्किणीरवयुतं शृङ्गारसारोदयम् ध्यायेदीप्सितसिद्धिदं शिवसुतं श्रीद्वादशाक्षगुहं केटम् कुक्कुटमङ्कुशं च वरदं पाशं धनुश्चक्रकम् वज्रं शक्तिमसिं च शूलमभयं दोर्भिर्धृतं षण्मुखम् ध्यायेत् चित्रमयूरवाहनशुभं चित्राम्बरालङ्कृतम् इति ध्यानम्। अथ सहस्रनामस्तोत्रम्। अचिन्त्यशक्तिरनघस्त्वक्षोभ्यो ह्यपराजितः अनाथवत्सलो मोघस्त्वशोकोऽप्यजरो भयः अत्युदारो ह्यगहरस्वग्रगण्योऽग्रिजासुतः अनन्तमहिमापारोऽनन्तसौख्यप्रदो व्ययः अनुत्तमोऽक्षयो नादिरप्रमेयोऽक्षरोच्युतः अकल्मषोऽभिरामोऽग्रदुर्याश्चामितविक्रमः अतुलस्त्वमृतो घोरस्त्वनन्दोऽनन्तविक्रमः अनाथनाथो ह्यमलो ह्यप्रमत्तोऽमरप्रभुः अरिन्दमोऽखिलाकारस्त्वनिमादिगुणाग्रणीः अचञ्चलोऽमरस्तुत्यो ह्यकळङ्कोऽमिताशनः अग्निभूरणवद्याङ्गो हृद्भूतोऽभीष्टदायकः अतीन्द्रियो ह्यमेयात्मा हृद्युष्यो व्यक्तलक्षणः आपद्विनाशकस्त्वार्यस्त्वाड्यस्त्वागमसंस्तुतः आर्तसंरक्षणस्त्वाद्यस्त्वानन्दस्त्वार्यसेवितः आश्रितेष्टार्थवरदो ह्यनन्तार्थफलप्रदः आश्चर्यरूपस्त्वानन्द आपन्नार्तिविनाशनः इभवक्त्रानुजस्त्विष्टस्त्विभासुरहरात्मजः इतिहासश्रुतिस्तुत्य इन्द्रभोगफलप्रदः इष्टापूर्तिफलप्राप्तिरिष्टेष्टवरदायकः इहामुत्रेष्टफलदस्त्विष्टदस्त्विन्द्रवन्दितः ईडनीयस्त्वीशपुत्र ईप्सितार्थप्रदायकः इति भीतिहरश्चेद्य ईषणत्रयवर्जितः उदारकीर्तिरुद्योगी चोत्कृष्टोर्पराक्रमः उत्कृष्टशक्तिरुत्साही उदारश्चोत्सवप्रियः उज्जृम्भ उद्भवश्चोग्र उदग्रश्चोग्रलोचनः उन्मत्तश्चोष्णशमन उद्वेगघ्नोरगेश्वरः उरुप्रभावश्चोदीर्णश्चोमासूनुरुदारधीः ऊर्ध्वरेतस्तुतस्तूर्ध्वगतिदस्तूर्विपालकः ऊर्जितस्तूर्ध्वगस्तूर्ध्व ऊर्ध्वलोकैकनायकः ऊर्जवानूर्जितोदारस्तूर्जितोर्जितशासनः ऋषिदेवगणस्तुत्यरुणत्रयविमोचनः ऋजुरूपो ऋजुकरो ऋजुमार्गप्रदर्शनः ऋतम्भरो ऋजुप्रीतो ऋषभस्तृद्धिदो ऋचः लृळोतोद्धारकोल्लृतभवपाशप्रभञ्जनः येनाङ्कधरसत्पुत्रस्त्वेकयेन प्रणाशनः ऐश्वर्यदश्चैन्द्रभोगी जैरीहश्चैन्द्रवद्युतिः ओजस्वी औषधीस्थानश्चोषोदश्चोदनप्रियः
औदार्यशीलस्थौपमेय औग्रस्थौन्नत्यदायकः औदार्यस्थौषधाकारस्थौषधिस्थौषधधारकः अंशुमाल्यंशुमालाढ्य अम्बिकातनयोन्नदः अन्धकारिसुतोऽन्धत्वहारी ह्यम्बुजलोचनः अस्तमायोमराधीशो ह्यस्पष्टोस्तोकपुण्यदः अस्तामित्रोस्तरूपश्च स्करत्सुगतिदायकः कार्तिकेयः कामरूपः कुमारक्रौञ्चधारणः कामदः कारणः काम्यः कमनीयः कृपाकरः काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः कीर्तिकृत्कुट्कुटधरः कूटस्थः कुवलेक्षणः कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः कृशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत् कामरूपः कल्पतरुः कान्तः कल्पितदायकः कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः कलुषघ्नः क्रियाशक्तिः कठोरकवचीकृतिः कोमलाङ्गः कुहूप्रीतः कुत्सितघ्नः कलाधरः ख्यातखेटधरः खड्गी खट्वाङ्गी खलनिग्रहः ख्यातिप्रदः खेचरेश ख्यातेः केचरस्तुतः हरतापहरः कस्तः केचरः केचराश्रयः खण्डेन्दुमौलितनयः खेला केचरपालकः हस्तप्रियः खण्डिताः केचरीजनपूजितः गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः गतिप्रदो गुणनिधिर्गम्भीरो गिरिजात्मजः गूढरूपो गदहरः गुणाधीशो गुणाग्रणीः गोधरो गहनो गुप्तो गर्वघ्नो गुणवर्धनः गुह्यो गुणज्ञो गीतज्ञो गतातङ्को गुणाश्रयः गद्यपद्यप्रियो गुण्यो गोत्सुतो गगनेचरः गणनीयचरित्रश्च गतक्लेशो गुणार्णवः घूर्णिताक्षो गृणनिधिर्घनगम्भीरघोषणः घण्टानादप्रियो घोराघौघनाशो घनप्रियः घनानन्दो घर्महन्ता घृणिमान् घृष्टिपातकः घृणी घृणाकरो घोषो घोरदैत्यापहारकः घटितैश्वर्यसन्दोहो घनार्थी घनविक्रमः चित्रकृच्चित्रवर्णश्च चञ्चलश्चामरद्युतिः चिन्मयश्चित्स्वरूपश्च चिदानन्दश्चिरन्तनः चित्रचेरश्चित्रतरश्चिन्तनीय च मत्कृतिः चोरघ्नश्चतुरश्चारुचामीकरविभूषणः चन्द्रार्ककोटिसदृशश्चन्द्रमौळितनूभवः छादिताङ्गश्चद्महन्त्राच्छेदिताखिलपातकः छटीकृतमहाक्लेश छत्रीकृतमहायशाः छेदिताशेषसन्तापश्चरितामृतसागरः छन्नत्रैगुण्यरूपश्च छिन्नैनाश्छिन्नसंशयः छन्दोमयश्चन्दगामी छिन्नपाशश्च विच्छदः जगद्धितो जगत्पूज्यो जगज्येष्ठो जगन्मयः
जनको जाह्नवी सूनुर्जिता मित्रो जगद्गुरुः जयी जितेन्द्रियो जेत्रा जरा मरणवर्जितः ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः जम्भारिवन्द्यो जयदो जगज्जनमनोहरः जगदानन्दजनको जनजाड्यापहारकः जपाकुसुमसङ्काशो जनलोचनशोभनः जयेश्वरो जगद्व्याप्तो जनजन्मनिबर्हणः जयदो जन्तुतापघ्नो जितदैत्यमहाव्रजः जितामायो जितक्रोधो जितदम्भो जनप्रियः जञ्झूनिलमहावेगो झटिताशेषपातकः झर्झरीकृतदैत्यौघो झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः टङ्कारनृत्यविभवष्टङ्कवज्रध्वजाङ्कितः टङ्किताखिललोकश्च टङ्कितैनस्तमोरविः डम्बरप्रभवो डम्बोडम्बाडमरुकप्रियः डमरोत्कटसन्नादो डमरोत्कटजाण्डजः ढक्कानादप्रियकरो ढलितारवसङ्कुलः ढाकितामरसन्दोहो ढुण्डिविघ्नेश्वरानुजः तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपो रूपस्तपोमयः त्रयीमयस्त्रिकालज्ञस्त्रिमूर्तिगुणात्मकः त्रिदशेषस्तारकारिस्तापघ्नस्तापसप्रियः तुष्टिदस्तुष्टिकृत्तीक्ष्णस्तपो रूपस्त्रिकालवित् स्तोतास्तव्यस्तव प्रीतस्तुतिस्तोत्रस्तुतप्रियः स्थितस्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः स्थविष्टस्थविरस्थूल स्थानदस्थैर्यदस्थिरः दान्तोदया परो दाता दुरितघ्नो दुरासदः दर्शनीयो दयासारो देवदेवो दयानिधिः दुराधर्षो दुर्विगाह्यो दक्षो दर्पणशोभितः दुर्धरो दानशीलश्च द्वादशाक्षो द्विषड्भुजः द्विषट्कर्णो द्विषड्बाहुर्दीनसन्तापनाशनः दन्तशूकेश्वरो देवो दिव्यो दिव्याकृतिर्दमः दीर्घवृत्तो दीर्घबाहु दीर्घदृष्टिर्दिवस्पतिः दण्डो दमयिता दर्पो देवसिंहो दृढव्रतः दुर्लभो दुर्गमो दीप्तो दुष्प्रेक्षो दिव्यमण्डलः दुरोदरघ्नो दुःखघ्नो दुरारिघ्नोऽतिशाम्पतिः दुर्जयो देवसेनेशो दुर्ज्ञेयो दुरतिक्रमः दम्भो दृप्तो देवऋषिर्दैवज्ञो दैवचिन्तकः दुरन्धरो धर्मपरो धनदो धृतिवर्धनः धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः धनाध्यक्षो धनपतिर्धृतिमान् धृतकिल्बिषः धर्महेतुर्धर्मशूरो धर्मकृद्धर्मविद्रुमः धाता धीमान् धर्मचारी धन्यो धुर्यो धृतव्रतः नित्योत्सवो नित्यतृप्तो निर्लेपो निश्चलात्मकः निरवध्यो निराधारो निष्कलङ्को निरञ्जनः निर्ममो निरहङ्कारो निर्मोहो निरुपद्रवः नित्यानन्दो
नित्यानन्दो निरातङ्को निष्प्रपञ्चो निरामयः निरवद्यो निरीहश्च निर्द्वन्द्वो निर्मलात्मकः नित्यानन्दो निर्जरेशो निस्सङ्गो निगमस्तुतः निष्कळङ्को निरालम्बो निष्प्रत्यूहो निजोद्भवः नित्यो नित्यैककल्याणो निर्विकल्पो निराश्रयः नेता निधिर्नैकरूपो निराकारो नदीसुतः पुलिन्दकन्यारमणो पुरजित्परमप्रियः प्रत्यक्षमूर्ति प्रत्यक्ष परेश पूर्णपुण्यदः पुण्यकरो पुण्यरूपो पुण्यः पुण्यपरायणः पुण्योदय परञ्ज्योतिः पुण्यकृत् पुण्यवर्धनः परानन्द परात्पर पुण्यकीर्तिः पुरातनः प्रसन्नरूप पाण्ड्येश पन्नगः पापनाशनः प्रणतार्तिहर पूर्ण पार्वतीनन्दन प्रभुः पूतात्मा पुरुष प्राण प्रभव पुरुषोत्तमः प्रसन्न परमस्पष्ट पर परिवृढ परः परमात्मा परब्रह्म परार्थ प्रियदर्शनः पवित्र पुष्टिद पूर्ति पिङ्गळ पुष्टिवर्धनः पापहारी पाशधर प्रमत्तासुरशिक्षकः पावन पावक पूज्य पूर्णानन्द परात्परः पुष्कर प्रवर पूर्व पितृभक्त पुरोगमः परब्रह्म स्वरूपश्च परमैश्वर्यकारणः प्राणद प्राणजनक प्रतिष्ठ पावकोद्भवः परार्थद पुष्टिकर प्रकाशात्मा प्रतापवान् प्रज्ञापर प्रतिष्ठार्थो पृथु पृथु पराक्रमः फणीश्वर फणिवर फणामणिविभूषणः फलद फलहस्तश्च फुल्लाम्बुविलोचनः फच्छाटित पापौघ फणिराजविभूषणः बाहुलेयो ब्रह्मरूपो बलिष्ठो बलवान् बली ब्रह्मेश विष्णुरूपश्च बुद्धो बुद्धिमताम्बरः बालरूपो बृहद्गर्भो ब्रह्मचारी बुधप्रियः बहुश्रुतो बहुमति ब्रह्मण्यो ब्राह्मणप्रियः बलप्रमथनो ब्रह्म बहुरूपो बहुप्रदः बृहद्भानुतनुभूतो बृहत्सेनो विलेशयः बहुबाहुबल श्रीमान् बहुदैत्यविनाशकः बिलद्वारान्तराळस्थो बृहच्छक्तिधनुर्धरः बालार्कद्युतिमान् बालो बृहद्वक्षा बृहत्तमः भव्यो भोगीश्वरो भाव्यो भावनाशो भवप्रियः भक्तिगम्यो भयहरो भागग्नो भक्तसुप्रियः भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः भ्राजिष्णुर्भावनो भर्ता भीमो भीमपराक्रमः भूतिदो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः भावको भद्रकृद्भूष्टुर्भावकेष्टो भवोद्भवः भवतापप्रशमनो भोगवान् भूतभावनः भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः भूरि भोगप्रदो भद्रो भजनीयोऽभिषक्पतिः महासेनो महोदारो महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यो महोत्साहो महाबलः
मेधावी मेखली महान् मुनिस्तुतो महामान्यो महानन्दो महायशाः महोर्जितो माननिधिर्मनोरथफलप्रदः महोदयो महापुण्यो महाबलपराक्रमः मानदो मतिदो मानी मुक्ता माला विभूषणः मनोहरो महामुख्यो महर्धिमूर्तिमान् मुनिः महोत्तमो महोपायो मोक्षदो मङ्गलप्रदः मुदाकरो मुक्तिदाता महाभोगो महोरगः यशस्करो योगयोनिर्योगिष्ठो यमिनाम्बरः यशस्वी योगपुरुषो योग्यो योगनिधिर्यमी यतिसेव्यो योगयुक्तो योगविद्योगसिद्धिदः यन्त्रो यन्त्री च यन्त्रज्ञो यन्त्रवान् यन्त्रवाहकः यातनारहितो योगी योगेशो योगिनाम्बरः रमणीयो रम्यरूपो रसज्ञो रसभावकः रञ्जनो रञ्जितो रागिणे रुचिरो रुद्रसम्भवः रणप्रियो रणोदारो रागद्वेषविनाशनः रत्नाचिरुचिरो रम्यो रूपलावण्यविग्रहः रत्नाङ्गदधरो रत्नभूषणो रमणीयकः रुचिकृद्रो च मानश्च रञ्जितो रोगनाशनः राजीवाक्षो राजराजो रत्नमाल्यानुलेपनः ऋग्यजुस्साम संस्तुत्यो रजः सत्त्वगुणान्वितः रजनीशकलारम्यो रत्नकुण्डलमण्डितः रत्नसन्मौलिशोभाढ्यो रजन्मञ्जीरभूषणः लोकैकनाथो लोकेशो ललितो लोकनायकः लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः लोकबन्धुर्लोकदाता लोकत्रयमहाहितः लोकचूडामणिर्लोकवन्द्यो लावण्यविग्रहः लोकाध्यक्षस्तु लीलावते लोकोत्तरगुणान्वितः वरिष्ठो वरदो वैद्यो विशिष्टो विक्रमो विभुः विबुधाग्रचरो वश्यो विकल्पपरिवर्जितः विपाशो विगतातङ्को विचित्राङ्गो विरोचनः विद्याधरो विशुद्धात्मा वेदाङ्गो विबुधप्रियः वचस्करो व्यापकश्च विज्ञानी विनयान्वितः विद्वत्तमो विरोधिज्ञो वीरो विगतरागवान् वीतभावो विनीतात्मा वेदगर्भो वसुप्रदः विश्वदीप्तिर्विशालाक्षो विजितात्मा विभावनः वेदवेद्यो विधेयात्मा वीतदोषश्च वेदवित् विश्वकर्माजितभयो वागीशो वासवाचितः वीरध्वंसो विश्वमूर्तिर्विश्वरूपो वराननः विशाखो विमलो वाग्मी विद्वान् वेदधरो वटुः वीरचूडामणिर्वीरो विद्येशो विबुधाश्रयः विजयी विनयी वेत्ता वरीयान् वीरजो वसुः वीरघ्नो विज्वरो वेद्यो वेगवान् वीर्यवान् वशी वरशीलो वरगुणो विशोको वज्रधारकः शरजन्मा शक्तिधरः शत्रुघ्नः शिखिवाहनः
श्रीमान् शिष्टश्रुतिः शुद्धः शाश्वतः श्रुतिसागरः शरण्यः शुभदः श्रीमान् शिष्टेष्टः शुभलक्षणः शान्तः शूलधरः श्रेष्ठः शुद्धात्मा शङ्करः शिवः शितिकण्ठात्मजः शूरः शान्तिदः शोकनाशनः षण्मातुरः षण्मुखश्च षड्गुणैश्वर्यसंयुतः षट्चक्रस्थ षडूर्मिघ्नः षडङ्गः श्रुतिपारगः षड्भावरहितः षट्कः षट्शास्त्रश्रुतिपारगः षड्वर्गदाता षड्ग्रीवः षडरिघ्नः षडाश्रयः षट्किरीटधरः श्रीमान् षडाधारश्च षट्क्रमः षट्कोणमध्यनिलयः षण्डत्वपरिहारकः सेनानी सुभगस्कन्दः सुरानन्दः सतां गतिः सुब्रह्मण्यः सुराध्यक्षः सर्वज्ञः सर्वदः सुखी सुलभः सिद्धिदः सौम्यः सिद्धेशः सिद्धिसाधनः सिद्धार्थः सिद्धसङ्कल्पः सिद्धः साधु सुरेश्वरः सुभुजः सर्वदृक्साक्षी सुप्रसादः सनातनः सुधापतिः स्वयं ज्योतिः स्वयं भू सर्वतोमुखः समर्थः सत्कृतिः सूक्ष्मः सुघोषः सुखदः सुकृतः सुप्रसन्नः सुरश्रेष्ठः सुशीलः सत्त्वसाधकः सम्भाव्यः सुमनस्सेव्यः सकलागमपारकः सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः सर्वलक्षणसम्पन्नः सत्यधर्मपरायणः सर्वदेवमयः सत्यः सर्वदामृष्टान्नदायकः सुयमी सुमना सत्य सर्वविघ्नविनाशनः सर्वदुःखप्रशमनः सुकुमारः सुलोचनः सुग्रीवः सुशिरस्यारः सुराराध्यः सुविक्रमः सुरारिघ्नः स्वर्णवर्णः सर्पराजः सदा शुचिः सप्तार्चिभूसुरवरः सर्वायुधविशारदः हस्तिचर्माम्बरसुतो हस्तिवाहनसेवितः हस्तचित्तायुधधरो हृताघो हसिताननः हेमभूषो हरिद्वर्णो हृष्टदो हृष्टिवर्धनः हेमाद्रिभिद्धं स्वरूपो हुङ्कारो हतकिल्बिषः हेमाद्रिजाता तनुजो हरिकेशो हिरण्मयः हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हरिः हिरण्यवर्णो हितकृत् हर्षदो हेमभूषणः हरप्रियो हितकरो हतपापो हरोद्भवः क्षेमदक्षेमकृत् क्षेम क्षेत्रज्ञक्षामवर्जितः क्षेत्रपालक्षमाधार क्षेम क्षेत्रक्षमाकरः क्षुद्रज्ञक्षान्तिदक्षेम क्षितभूषक्षमाश्रयः क्षालिताघक्षितिधर क्षीणसंरक्षणक्षमः क्षणभङ्गुरसन्नद्धघनशोभितदर्पकः क्षितीन्द्रनाथतनया मुखपङ्कजभास्करः इति नाम्नां सहस्राणि षण्मुखस्य च नारद यः पठेत् शृणुयाद्वापि भक्तियुक्तेन चेतसा स सद्यो मुच्यते पापैर्मनोवाक्काय सम्भवैः आयुर्वृद्धिकरं पुंसां स्थैर्यवीर्यवर्धनम् वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति तस्मात् सर्वात्मना ब्रह्मन् नियमेन जपेत् सुधीः
इति स्कान्दपुराणे ईश्वर प्रोक्ते अगस्त्य नारद संवादे सुब्रह्मण्य सहस्रनाम स्तोत्रम् सम्पूर्णम्।